भक्तानामहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तं उपास्महे एकदन्तं उपास्महे। क्षीरोदन्नप्रदेशे शुचिमणिविलसत्सयुक्तै मौक्तिकानां मालावृत्तानस्तस्फटिकैर्वैवैक्तिकै मण्डिताङ्गै शुभ्रैरभ्रैरुपैर्वर्षै आनन्दीनः पुण्यादिर्गेण गदाशङ्खपाणिर्मुकुन्दः ऊहोपादो यस्य नाभिर्वेदुष्णचन्द्रसूर्योचनेत्रे कर्णावास्याशिरोद्योगमुपमगधर्मो यस्य वासोऽयमब्धिः अन्तस्तं यस्य विश्वं स्वर्णकवो भोगि गन्धर्वदैत्यं चित्रं रम्यते त्रिगुणपुरुषं विष्णुमीशं नमामि शान्ताकारं भुजगसेनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीर्वेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा नमामि विष्णुं शिरसा चतुर्भुजम्। विष्णुसहस्रनामस्तोत्रं प्रारम्भः। यस्यद्विरदोक्त्राद्या पारिषद्याः परस्थितं विष्णुं सततं विश्वक्सेयं तमास्ते व्यासं वसिष्ठनप्तारं शक्तेः गोत्रमकल्मषं पराशात्मजं वन्दे स्मृतां तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मणे वासिष्ठाय नमो नमः अधिकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ओम नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पाय उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरस्यान्तरं पुनरेव भाष्याभ्यभाषत। युधिष्ठिरोवाच किमेकं दैवतं लोके किं वां व्यापं परायणं स्तुवन्तगं मच्चन्तप्रामविर्मानवा शुभं को धर्मः सर्वधर्माणां लोकः परमो मतः किं जपमुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीकृष्णोवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सद्गोद्विदः तमेव चार्चय नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन्नमस्यं च यजमानस्तमेव च आराधनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखादिको भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महाद्भुतं सर्वभूतभोर्ध्वम् एष मे सर्वधर्माणां धर्मो अधिकतमो नः यद्भक्त्या पुण्डरीकाक्षास्तवैरेच्चेन्नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवानां च भूतानां यो वेत्पिताः यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् च प्रलयं यान्ति पुनरेवैकक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणुपापभयापं यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिर्परिगीतानि तानि वक्ष्यामि भूतये। विष्णोर्नाम सहस्रस्य वेदव्यासो महाऋषिः छन्दो अनुष्टुप् तथा देव भगवान् देवकीस्तः अमृतां शुद्धो बीजं शक्तिर्देवकीनन्दनः विशालावृतं तस्य शान्तिर्देवी विजयते विष्णुं विष्णुं महाविष्णुं प्रभुविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। विश्वं विष्णुर्वशत्कारो भूतभव्यभवप्रभुः भूतभावो भूतात्मा भूतभावनः भूतात्मा